स्वरूपः वशवो वदन्ति दानो सानो मन्त्रेषु मुञ्चन्तकालस्माकं मुहूर्तस्तुमुहूर्तोऽस्तुम् एतस्य मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां ये ये ग्रहाः अत्यन्तमनुकूलतास्तुम् ॐ मद्राविश्वकर्मदेवताभ्यमहम् ॐ विश्वकर्मदिशान्तस्तनपसुम्पासोऽस्मान् पादस्मै नमः प्रजापतिपुत्रो वर्णोत्पन्नपिशापतिस्तनपसुम्पासोऽस्मान् पादस्मै नमः ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो नमो गुरुभ्यः ॐ श्रीमदाशक्तिमब्रह्मस्वरूपाभ्यां वामेश्वराभ्यो नमः श्रीनारायणाभ्योऽहं वाणीमेघभवाभ्योऽहं शचीकुन्दराभ्योऽहं संध्याभास्कराभ्योऽहं अग्नये नमः ఒకసారి అందరూ సూర్య భగవానికి నమస్కారం చేసుకోండి సాక్షాత్ ప్రత్యక్ష జ్యోతిస్వరూపం సూర్య భగవాన్ దేవత అగ్నయే నమః సర్వేభ్యో మహాజనేభ్యో నమః మీరు మీ యొక్క తల్లిదండ్రులకు మనసులో స్మరించుకుంటూ పలకండి మమ మాతా పితృభ్యో अपवित्रः सर्वावस्थानपतिभं यस्मै विश्वकर्माणं आचम्यस्तो वक्षाल्यहम् ॐ विश्वगणेश्वरः దీక్ష తీసుకునేవారు ముందుగా ఒకసారి ఇలా తీర్థం ఇచ్చిన తర్వాత మీ యొక్క రెండు చేతులను ఇలా శుభ్రం చేసుకోండి. మొదటిసారి ఇచ్చిన తర్వాత 3 సార్లు ఇచ్చిన తర్వాత శబ్దం రాకుండా తీసుకోండి. శబ్దం రావాలి. మళ్ళా చివరి ఇచ్చిన తర్వాత మళ్ళా చేతులు శుభ్రం చేసుకోండి. అది కూడా దీక్ష. आयान्तुं श्रीश्वरीवरदेवतां श्रीं मालादीक्षं मालादीक्षाधिष्ठानदेवताभ्यमहं देवतापूजार्थं परिशोधकेन पूजाद्रव्याणि सम्प्रोक्ष्यहं देवम् आत्महं च सम्प्रोक्ष्यहं वरन्द्रपैना नीरुकलम् नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः इति श्रीपरमेश्वरस्वरूपं श्रीं रुद्राक्षमाधिष्ठानदेवताभ्यो नमः ॐ श्रीभाषादिशिवास्वगजदास्वत्यागमान्त्यानिदो श्वेताभ्यागसुत्तमोक्तियर्थाङ्गत्वाङ्गत्वहें सोमलोकलिं वन्दे गवीश्वरीश्वरमो ओङ्कारचित्रूपिं श्रीश्वरी वरदेवताभ्यो नमः ह्रीं ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि ॐ अस्मदेवन्दस्मात् सुरप्राणविनोदेवोद्यञ्जत्वस्य सूर्यमत्संसमदि आनस्वस्ति अमृतमयि प्राणानायुरास्तानुप्रदेहं श्रीश्वरी वरदेवताभ्योऽहं तिरो भुवन् तदो भुवन् सुमुखो भुवन् सुप्रसन्नो भुवन् स्थिर आसनं कुरुहं ईश्वरी देवताभ्यं विदुपमन्त्रापयामि ॐ वेदादिवन्नसम्भूतं नादरूपं निरामयम् अज्ञानजलश्चात्यं दण्डानादं श्रावयहं श्रीमन्वसी चक्रदेवता श्रीश्वरी देवताभ्यमहं दण्डानादं श्रावयामि साध्यं च सम्यक्तं वैनायुतं प्रियं प्रधानमङ्गलं दीपं त्रिलोक्यदिवापहं भक्तादिवैक्षामि देवाय परमात्मने कायमां लोकात् घोराद्योतिर्नमोऽस्त्यं चक्रदेवता श्रीश्वरी देवताभ्यहं नीराजं जीवन्दस्य हामिं दीपामीयं समर्पयामि नारिकेलफलोदकं समर्पयामि